नमस्ते। व्याकरणाध्ययनस्य प्रयोजनानि अधिकृत्य वयं पठामः। शब्दानुशासनस्य प्रयोजनानि मुख्यप्रयोजनानि कानि इति विषयम् अधिकृत्य पठामः। अत्र मुख्यं गौणमिति भेदेन प्रयोजनद्वयं वर्तते। किं मुख्यं गौणमिति भेदेन प्रयोजनद्वयं वर्तते। तत्र मुख्यानि प्रयोजनानि कति? मुख्यानि प्रयोजनानि पञ्च मुख्यप्रयोजनानि सन्ति। शब्दानुशासने पञ्च मुख्यप्रयोजनानि सन्ति। ते के? रक्षोहागमलघ्वसन्देहाः प्रयोजनमिति। रक्षोहागमलघ्वसन्देहाः प्रयोजनमिति पञ्च मुख्यप्रयोजनानि सन्ति। रक्षोहागमलघ्वसन्देहाः तत्र रक्षा, ऊहः, आगमः, लघु असन्देहः इति। रक्षा, ऊहः, आगमः, लघु असन्देहाः इति एतानि पञ्चप्रयोजनानि सन्ति। तत्र प्रथमं किं भवति? रक्षा नाम किं? वेदानाम् अध्ययनं, वेदानां रक्षणं। रक्षा नाम वेदानां रक्षणं। कस्य रक्षणम् उच्यते? वेदानां रक्षणं। तत्र मुख्यमिति पदेन किं? मुखमिव इत्यर्थे मुखशब्दात् मुखं मुख्यं खलु। मुखमिव इत्यर्थे मुखशब्दात् शाखादिभ्यो यः इति सूत्रेण यप्रत्यये मुख्यशब्दः सिद्ध्यति। कथं सिद्ध्यति? मुखमिव इत्यर्थे मुखशब्दः शाखादिभ्यो यः इति सूत्रेण यप्रत्यये मुख्यशब्दः सिद्ध्यति। अयं शब्दः अस्य शब्दस्य अर्थः कः? प्राधान्यं वर्तते। प्राधान्यम् इत्यर्थोपि प्रसिद्धः। मुख्यं नाम प्राधान्यम् इत्यर्थोपि प्रसिद्धः। प्रयोजनं नाम किं? युज्यते अनेन इत्यर्थे प्र इत्युपसर्गपूर्वात् युजिर्योगे इति धातोः करणाधिकरणयोश्च इति सूत्रेण करणे लुट् प्रत्यये प्रयोजनशब्दः सिद्ध्यति। कथं सिद्ध्यति? युज्यते अनेन इति योगः इत्यर्थः खलु। युज्यते अनेन इत्यर्थे प्र इति उपसर्गपूर्वक युजिर्योगे इति धातोः करणाधिकरणयोश्च इति सूत्रेण लुट् प्रत्यये अनुबन्धलोपे प्रयोजनशब्दः सिद्ध्यति। प्रयोजनं नाम किं? प्रयोजनं नाम हेतुः इत्यर्थः। अत्र शब्दानुशासनस्य प्रयोजनानि वदामः। रक्षादीनि पञ्चप्रयोजनानि इत्युक्तं खलु। रक्षादीनि पञ्चप्रयोजनानि इत्युक्ते रक्षोहागमलघ्वसन्देहाः इति। रक्षादीनि पञ्च मुख्यप्रयोजनानि। तत्र रक्षार्थं वेदानाम् अध्येयं व्याकरणं। लोपागमवर्णविकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति इति। रक्षार्थं वेदानाम् अध्येयं व्याकरणं। लोपागमवर्णविकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति इति। तत्र व्याकरणाध्ययनस्य पञ्चप्रयोजनानि खलु। तत्र पञ्चसु मुख्येषु आद्यं भवति किम्? आद्यं भवति रक्षा। पञ्चसु मुख्येषु प्रयोजनेषु आद्यं प्रयोजनमिदं रक्षा नाम किं? पालनम् इत्यर्थः। रक्षपालने इति धातु। रक्षपालने इति धातोः भावार्थे गुरोश्च हलः इति सूत्रेण अप्रत्यये रक्षा इति पदम्।
रक्ष धातुः कः रक्षपालने रक्षपालने इति धातोः भावार्थे गुरोश्च हलः इति सूत्रेण अप्रत्यये रक्षा इति जाते रक्षा दीर्घो नास्ति ततः किं स्त्रीवाचकत्वात् टाप् प्रत्यये अनुबन्धलोपे रक्षा इति रूपं रक्षा नाम रक्षणम् इत्यर्थः रक्षा नाम रक्षणम् इत्यर्थः किं रक्षणं केषां रक्षणं वेदानां रक्षणं रक्षार्थं वेदानाम् अध्येयं व्याकरणं लोभागमवर्णविकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति इति अत्र रक्षा कीदृशजनानां भवति अत्र रक्षा न साधूनां न भवति व्याकरणाध्ययनेन व्याकरणाध्ययनं विना वेदानां रक्षा कर्तुं न शक्यते इत्यर्थः तदर्थं किम् आवश्यकं व्याकरणाध्ययनम् अवश्यं कर्तव्यमेव व्याकरणाध्ययनं विना वेदानां रक्षा कर्तुं न शक्यते इत्यर्थः तत्र प्रथमं प्रयोजनं समाप्य अनन्तरं द्वितीयं प्रयोजनम् उच्यते ऊहः खल्वपि ऊहः नाम किम् ऊहः ऊहः शब्दानुशासनस्य प्रयोजनेषु द्वितीयं भवति व्याकरणाध्ययनस्य प्रयोजनेषु ऊहः द्वितीयं प्रयोजनं भवति ऊह खल्वपि न सर्वै लिङ्ग न च ऊहः खल्वपि न सर्वै